ॐ ह्रीं श्रीं क्लीं ऐं वरं वं मं हं सं तं पं वं वं मं मं हं हं सं सं तं तं पं पं चं चं छ्वीं छीं श्वीं श्रीं द्रां द्रां द्रीं क्लीं द्रावै द्रावै नमो ऋते भगवते श्रीमते। ॐ ह्रीं क्रों मम पापं खण्डे खण्डे जहि जहि दह दह पच पच पाचय पाचय। ॐ नमो अरं झं छ्वीं श्रीं हं सं झं वं दह यः सः क्षां क्षीं क्षुं क्षं क्षैं क्षौं क्षौं शं क्षः श्रीं द्रां द्रीं ह्रूं श्रैं श्रैं श्रौं श्रौं श्रीं ह्रः द्रां द्रीं द्रावै द्रावै नमो ऋते भगवते श्रीमते ठ ठ। अस्माकं श्रीरस्तु, प्रतिरस्तु, तुष्टिरस्तु, पुष्टिरस्तु, शान्तिरस्तु, कान्तिरस्तु, कल्याणमस्तु, स्वाहा। एवम् अस्माकं कार्यसिद्ध्यर्थं सर्वविघ्ननिवारणार्थं श्रीमद्भगवदर्हत् सर्वज्ञ परमेष्टि परम पवित्राय नमो नमः। अस्माकं श्री शान्ति भट्टारक पाद पद्म प्रसाद सत्यं शिवलायुरारोग्यैश्वर्य अभिवृद्धिरस्तु। सत्यं च शिष्य प्रशिष्य सदन्तु नः। ॐ रश्वादय वर्धमान चतुर्विंशति अर्हन्तो भगवन्तः सर्वज्ञः परमङ्गलनामधेयः अस्माकम् इहामुत्र च सत्यं तन्वन्तु सद्धर्म कार्येषु इहामुत्र च सत्यं पृच्छन्तु नः। ॐ नमो हृदय भगवते श्रीमते श्रीमत्पार्श्वतीर्थङ्कराय श्रीमन्नत्रयरूपाय दिव्यतेजोमूर्तये प्रभामण्डलमण्डिताय द्वादशखण्डसहिताय अनन्तचतुष्टयसहिताय समश्रं केवल ज्ञानलक्ष्मीशोभिताय अष्टादशदोषैकाय अजराय अपपाय अस्माकं श्रेष्ठी श्रीमान हिमांशु जैन जी सुनपुरा निवासिना सब हिमांशु जी सुनपुरा निवासिना सब परिवार एवं श्रेष्ठी श्रीमान अभिषेक जी, अक्षय जी, रविकांत जी, संदीप जी, हिमांशु जी एवं अभयदानं संयुक्त परिवारस्य एवं श्रेष्ठ श्रीमान गौरव जी, रजनी जी, मेहरू जी सुनपुरा निवासिना सपरिवार एवं श्रेष्ठ श्रीमान अशोक कुमार जैन जी एडवोकेट, श्रीमती मीना जी आगरा निवासिना सपरिवार एवं श्रेष्ठ श्रीमान प्रफुल्ल कुमार जैन जी, श्रीमती उषा जी, राजन जी इंदौर निवासिना सपरिवार एवं श्रेष्ठ श्रीमती ममता जी, रिंकी जी, सविता जी, सुनीता जी, मंजू जी एवं ज्ञान दानम गुरुकुल के समस्त छात्र छात्र एवं अक्षय जी व्याधिं घिनन्तु, व्याधिं घिनन्तु, व्याधिं। विशेष दुष्कर्मशाय नमः। श्री शांतिनाथाय शांतिकराय सर्वविघ्न विनाशनाय सर्वरोग मृत्युविनाशनाय सर्वपर्कछतोपद्रव विनाशनाय मम कामं प्रतिकामं बलिकामं क्रोधं पापं वरं च अग्निवायुभयं सर्वशत्रुविघ्नं सर्वोपसर्गं सर्वविपजनानन्दनं सर्वविद्यानन्दनं सर्वगोकुलानन्दनं च सर्वराजानन्दनं सर्वग्राम नगर कीट कर्पट मटं पटन नामक संभानन्दनं सर्वानन्दनं कुरु कुरु स्वाहा। यत् सुखं त्रिषु लोकेषु व्याधिव्यसनवर्जितम् अभयं श्रीं आरोग्यं स्वस्तिरस्तु विधीयते शान्तिरस्तु शिवमास्तु जयोस्तु नित्यमारोग्यमस्तु। अस्माकं श्रेष्ठी कुमारी हर्षिता जैन जी के शुभ विवाह महोत्सव के उपलक्ष्य में एवं तुष्टिरस्तु, पुष्टिरस्तु, समृद्धिरस्तु, सर्व शांतिं कुरु कुरु स्वाहा। अयं सकलतीर्थात्मनल्पं दीनं वीनं शरीरं निरूपं कीर्तिं सिद्धिं वृद्धिं समृद्धिं प्रददानि सुदक्षय प्रतापं कान्तिं शान्तिं समाधिं जगन्मत्तमा शान्तिधारा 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 सम्पूजिकानां प्रतिपालिकानां यतेन्द्र सामान्यतपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञो करोतु शान्तिं भगवान् जिनेन्द्र करोतु शान्तिं भगवान् जिनेन्द्र करोतु शान्तिं भगवान्।